ओम या फलिनेर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रचोदास्तानो मुञ्चन्त्वगोहसः अर्चद प्रार्चद प्रियमेधासो अर्चद अर्चनपुत्रका उदपुरन्न दुष्मर्चद अर्चद प्रार्चद अयं मुहूर्त शुभ मुहूर्तो अस्तु शुभाभ्युदयार्थं च शुभे शोभने मंगले मुहूर्ते अत्र पृथिव्यायां जम्बूद्वीपे भरतवर्षे भरतखण्डे शताब्दे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे गंगा गोदावर्योर्मध्यदेशे भगवद्भागवताचार्य सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन प्रभवादिष्टि संवत्सराणां मध्ये स्वस्ति श्री विश्वावसो नाम संवत्सरे उत्तरायणे वसंत ऋतौ वैशाखमासे शुक्लपक्षे अद्य पौर्णम्यां शुभतिथौ वासरः वासरस्तु इंदुवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुणविशेषण विशिष्टायामस्यां शुभतिथौ अस्य श्री भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्ड नायकस्य देवदेवस्य जगद्गुरुर्नः जगद्रक्षणार्थं लीलयावतीर्णस्य श्री भूनीला समेत श्री कलियुग प्रत्यक्ष दैव श्री अलरमेल मंगा पद्मावती गोदा समेत श्री वेंकटेश्वर स्वामिनः कृपया यजमानस्य समस्त मंगलावाप्यर्थं संकल्पित अस्य भक्तस्य यजमानस्य गोत्रोद्भवस्य नामधेयस्य गोगिनुल्ल गोत्रोद्भवस्य गणेश्वरराव नामधेयस्य लोकेश्वरी नाम्नी श्रीनिवास नामधेयस्य सह कुटुंबानां सह बांधवानां च पुनगनील गोत्रोद्भवस्य चंद्रबाबु नायडु नामधेयस्य धर्मपत्नी भुवनेश्वरी नाम्नीं लोकेश नामधेयस्य धर्मपत्नी ब्रह्मणी नाम्नीं पुत्रस्य देवांश नामधेयस्य सह कुटुंबानां सह बांधवानां च रेचर्ल गोत्रोद्भवस्य बालकृष्ण नामधेयस्य धर्मपत्नी वसुधा नाम्नीं वसुंधरा नाम्नीं मोक्षज्ञा नामधेयस्य सह कुटुंबानां सह बांधवानां च చెప్పేటువంటి సంకల్పాన్ని చెప్పండి మమ మమ అస్మాకం సహ కుటుంబానాం సహ బాంధవానాం క్షేమ स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य धन धान्य पुत्र पौत्र अभिवृद्धि सिद्ध्यर्थम आध्यात्मिक आदिदैविक आदिभौतिक तापत्रय निवारण अर्थम मनः अभिलषित कामना सिद्ध्यर्थम श्रीमन् नारायण दिव्य अनुग्रह कृपा कटाक्ष फल सिद्ध्यर्थम मम नूतन व्यापार संस्थायां दिन दिन अभिवृद्धि सिद्ध्यर्थम नूतन संकल्पित चलनचित्र दिग्विजयता अवाप्ति अर्धम अद्य प्रारंभ दिवसे प्रारंभ समये ये ग्रहाः अरिष्ट स्थानेषु शुभस्थान फलसिद्ध्यर्थं भगवत भागवत आचार्य कृपा कटाक्ष फलसिद्ध्यर्थं अद्य आचार्य श्रीहस्तेन कारयिष्ये तनादोदध्यर्थं वृद्ध्यर्थम् अभ्युदयार्हिरण्यगर्भसमवर्तदाग्रे भूतस्य पतिरेकासेत् सदाचार पृथिवीन्द्यामुदीमां कस्मै देवाय हविषा विधेमा ओम तद्विष्णो परमं पदको सदा पश्यन्ति सूरयः देवेव चक्षुरा ततो तद्विप्रासो विपन्यवो जागृवान् सस्समेधते विष्णोर्यत्परमो पदौ ओम या फलिनेर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पति प्रचोदास्तानो मुञ्चन्त्वगोमसः तद्विष्णो परम
वामं भरगो सदा पश्यन्ति सूरयः दिवेव चक्षुराततौ तद्विप्रासो विपन्यवो जागृवान् सत्समिल्धते विष्णोर्यत्परमो पदौ ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् महादेव्यै च विद्महे श्रीभूसख्यै च धीमहि तन्नो नीलाः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नः शक्रः प्रचोदयात् ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् देवदेवस्य देव्याः अनन्दानन्दभोगोऽस्तु देव्याः अनन्दानन्दभोगो अस्तु तथास्तु दयामृततरङ्गिण्यां स्तरङ्गैरिव शीतलैः अपाङ्गैः सिञ्चते विश्वं वेङ्कटेशाय मङ्गलम् श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलाशासनपरैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् जय बोल वेंकटेश भगवान के जय अनयाध्यानावाहनादि षोडशोपचार पूजया आवाहित श्री कलियुग प्रत्यक्ष दैवालर्मेल मंगा पद्मावती गोदा समेत श्री वेंकटेश्वर स्वामिने नमः। धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः श्रीमायुष्यमारोग्यमावेधात् शोभामानो महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः शुभगुं शुभम्।
అయం ముహూర్త శుభముహూర్తో అస్తు. సుముహూర్తకాలే సూర్యాదీనాం నవానాం గ్రహాణామత్యంతానుకూల్యత ఫలసిద్ధిరస్తు. ధ్రువంతే రాజా వరుణో ధ్రువం దేవో బృహస్పతిః ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం. ధ్రువం ధ్రువేణ హవిషా కస్మై దేవా విబ్రువన్ అయం చ బ్రహ్మణస్పతిః. సుముహూర్తకాలే సూర్యాదీనాం నవానాం గ్రహాణామత్యంతానుకూల్యత ఫలసిద్ధిరస్తు. తథాస్తు. శుభగుం శుభం. ధ్రువంతే రాజా వరుణ ధ్రువం దేవో బృహస్పతిః ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం. భవతి శతాయుః పురుషస్య తేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్ఠతే. రోచనో రోచమానః శోభనః శోభమానః కళ్యాణః.